శ్రీ గోమాత్రే నమః. అద్య आङ्ग्लेयसंवत्सरप्रकारेण 2026 मार्च् मासे 5 दिनाङ्कः आदिवासरः. इदानीं सनातनपञ्चाङ्गप्रकारेण श्रीविश्ववसुनामसंवत्सरे उत्तरायणे शशिरऋतौ फाल्गुनमासे कृष्णपक्षे आदिवासरे सूर्योदयसमये एकादशी तिथि अनन्तरं द्वादशी तिथौ श्रवणनक्षत्रम् अनन्तरं धनिष्ठानक्षत्रम्. अद्य वासरः आदिदेवः सूर्यः. एषः देवः सर्वरोगनिवारकः. सर्वेषां शुभ अर्कवासरः. शुभमस्तु तदास्तु. अद्य अर्कदेवः नामस्मरणमुत्तमम्. अधुना अहं तस्य देवस्य प्रीत्यर्थम् एकं श्लोकं पठामि. अर्कपत्रं समाधाय रक्तपुष्पैः समर्चयेत्. भास्कराय नमस्तुभ्यं सर्वरोगनिवारणम्. अर्कपत्रमन्दारपुष्पसहितम् अर्कदेवं पूजनं कुर्वन्ति. सूर्यदेवं नमस्कारं कुर्वन्ति च. ते सर्वरोगान् निवारयन्ति.